कुसुम संकाशं काश्यपेयं महदद्युतिमम् तमोरिन् सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं सप ॐ दधे शङ्खतुषाराभं क्षीरोदानवसम्भवम् नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम् ॐ धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम् कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् ॐ प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधम् सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम् ॐ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभम् बुद्धिभूतं त्रिलोकेशं तन्नमामि बृहस्पतिम् हिमकुन्दमणालाभं दैत्यानां परमं गुरुम् सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् ॐ अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनमम्मि सिंहिका गर्भसम्भूतं तं राहुं प्रणमाम्यहम् ॐ पलाशपुष्पसङ्काशतारकाग्रहमस्तकम्मि रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् ॐ इति श्रीव्यासमुखोक्तितं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति ॐ नरनारीन्द्रपाणां च भवेत्तु दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम् ॐ ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुग्धवा इता सर्वा प्रशमं यान्ति व्यासो ब्रूतेन संशयहरि।